सर्वत्र गोविन्द नाम संकीर्तनम् गोविन्द गोविन्द नारायणाखिल गुरो भगवन् नमस्ते 94வது दशकम् तत्त्वज्ञानपत्तिः முதல் श्लोकम् शुद्धा निष्कामधर्मैः प्रवर गुरुगिरा तत्स्वरूपं परं ते शुद्धं देहीन्द्रियादि व्यपगतमखिल व्याप्तमावेदयन्ते नानात्वस्तौल्यकार्षयादितु गुणजवपुः संगतोऽध्यासितं ते वह्ने दारुप्रभेदेषु इव महदनुता दीप्तता शान्ततादि இரண்டாவது श्लोकम् आचार्याख्याधरस्तारणिसमनुमिल शिष्यरूपोत्तराणि आवेदोद्भासितेन स्फुटतरपरि बोधाग्निना दह्यमाने कर्माली वासनात् कृततनुभुवन भ्रान्तिकान्तारपूरे दाह्याभावेन विद्या शिखिनि च विरते त्वन्मयी कल्ववस्था மூன்றாவது श्लोकम् एवं त्वत्प्राप्तितोऽन्यो न हि खलु निखिल क्लेशहानेरुपायो नैकान्तात्यन्तिकास्ते ऋषिवदगद षड्गुण्य षट्कर्मयोगः दुर्वैकल्यैरकल्यापि निगमपथाः तत्फलान्यप्यवाप्ता मत्ता स्वां विस्मरन्तः प्रसजति पतने यान्त्यनन्तान् विषादान् நான்காவது श्लोकम् त्वल्लोकादन्यलोकः त्वनुभयरहितो यत्परार्धद्वयान्ते त्वद्भीतः सत्यलोकेऽपि न सुखवसतिः पद्मभू पद्मनाभ एवं भावे त्वधर्मार्जिता बहुतमसां काकथानारकानां तन्मे त्वं चिन्धि बन्धं वरद कृपण बन्धो कृपापूर सिन्धो ஐந்தாவது श्लोकम् याथार्थ्यात्वन्मयस्यैव हि मम न विभो वस्तुतो बन्धमोक्षौ माया विद्या तनुभ्यां तव तु विरचितौ स्वप्नबोधोपमौ तौ बद्धे जीवद्विमुक्तिं गतवति च भिदा तावती तावदेको भुङ्क्ते देहद्रुमस्थो विषयफलरसान् आपरो निर्व्यथात्मा आरावद् श्लोकम् जीवन्मुक्तत्वमेवं विधमिति वचसा किं फलं दूर दूरे तन्नामा शुद्ध बुद्धे न च लघु मनसः शोधनं भक्तितोऽन्यत् तन्मे विष्णो कृष्टिष्टाः त्वयि कृत सकल प्रार्पणं भक्तिभारं येन स्यामंशु किञ्चित् गुरुवचनमिल त्वत्प्रबोधः त्वदात्मा ఏడవది श्लोकम् शब्द ब्रह्मण्यपीह प्रयतितमनसः त्वां न जानन्ति केचित् कष्टं वन्द्यश्रमास्ते चिरतरमिह गां
बिभ्रते निष्प्रसूतिम् यस्यां विश्वाभिरामाः सकलमलहरा दिव्यलीलावताराः सच्चेत्सान्द्रं च रूपम् तव न निगदितम् तां न वाचं भ्रियासम्. एटावद् श्लोकम्. यो यावान् यादृशो वा त्वमिति किमपि नैवावगच्छामि भूमन् एवं चानन्यभावः त्वदनुभजन मे वाद्रिये चैद्यवैरिन् त्वल्लिङ्गानां त्वदङ्घ्रि प्रियजनसदसां दर्शनस्पर्शनादिः भूयान्मे त्वत्प्रपूजानतिनुति गुण कर्मानुकीर्त्यादरोऽपि. पदावद् श्लोकम्. यद्यल्लभ्येत तव समुपहृतम् देवदासोऽस्मि तेऽहम् त्वद्गेहोन्मार्जनाद्यम् भवतु मम मुहुः कर्म निर्मायमेव. सूर्याग्नि ब्रह्मणात्मादिषु लसित चतुर्बाहुमाराधये त्वाम् त्वत्प्रेमाद्रत्वरूपो मम सततम् अभिष्यन्दतां भक्तियोगः. पत्तावद् श्लोकम्. ऐक्यं ते दानहोम व्रतनियमतपः साङ्ख्ययोगैर्दुरापम् त्वत्सङ्गेनैव गोप्यः किल सुकृतितमाः प्रापुरानन्दसाद्रम् भक्तेष्वन्येषु भूयः स्वपि बहुमनुषे भक्तिमेव त्वमासाम् तन्मे त्वद्भक्तिमेव दृढय हरगदान् कृष्ण वातालयेश. ॐ सर्वत्र गोविन्द नाम संकीर्तनम्. गोविन्द गोविन्द नारायणाखिल गुरो भगवन् नमस्ते.